श्रीः श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीवरदभवस्तवः कविताजिककल्लोलिकन्यकाकान्तवक्षसे करुणादिगुणाढ्याय कमलानिधये नमः। सूर्यो विभूषितमस्तको वा सर्वेऽपि तेदिति सुता भगवंस्त्वमेव। तस्मादयं हि वरुणस्त्वयि देवदेवे सिंहं गते वरदनाम्नि हरौ भवर्ष। आरुह्य हंसमत एव भवान् करीश वीथीषु विश्वजनतानयनोत्सवानां स्रष्टा भवत्तदयमत्र सरस्वती च दाक्षिण्यतो वहति मय्यपि सन्नतेऽस्मिन्। ध्येयः सदा सवितृमण्डलमध्यवर्ती सन्ध्यां विधाय भगवानिति शास्त्रमस्तु। सेव्यः सदा सवितृमण्डलमध्यवर्ती सन्ध्यां विधाय भगवानित चात्र दुष्टम्। सुमेरुगिरिसन्निभे सुभगपक्षयुग्मान्विते सुवर्णमयविग्रहे श्रुतितनौ सुपर्णे स्थितः महेन्द्रमणिशैलवन् महितचक्रमुख्यान्वितः मनोरथगणान् विभुः मम विभाति सम्पूरयन्। हस्तिना च कमटेन तुन्दिले हस्तिना त्वरितमाह्यतः पुमान् हस्तिनापुरज पाण्डुजप्रियो हस्तिशैलदयितो विराजते। मारुतेरुपरिचारते पदं मेरुशृङ्गगतसूरसम्पदं निन्दतीव किल सत्यमुच्यते येन भानुरपि नैव दृश्यते। अशेषलोकानपि सर्वशेषिन् अहो विधातुं किल शेषभूतान्। आरुह्य शेषं विहतिं तनोषि वीथीषु सर्वास्वविशेषकान्तिः। सूर्यप्रभेति दिनमित्यवगम्य देव्यौ नैव स्थितिं सह तदा भवता प्रपन्ने। चन्द्रप्रभेति रजनीत्यवगम्य किन्तु साकं स्थितिं भगवता भवता प्रपन्ने। अनिमिषमखिलं नेत्रं गगने नन्तुं च सञ्चरति उचितमतामृतदानं कर्तुं हि करीश मोहिनीरूप। श्रीवेषं समुपागते भगवती श्रीदेवराजे कथं श्रीः स्त्रीस्तुष्टमना भुजान्तरगता माता हि सा यत्ततः अश्रीसन्नयमातता न हि वदं देवद्विषां पापिनां सरश्रीसन्नधुना ततोऽपि महतीं कुर्याद्वि रक्षामिति। वीथीषु केलीर्विविधा विधाय यालीं समारुह्य जनौघमध्ये आयान्तमम्बोरुहपत्रनेत्र मास्वादयन्तो वयमेव धन्याः। गानं रूपमतो विभूषणकुलं बर्हं च मौलं स्थितं दृष्ट्वा नन्दतु पीनदेहनिवहाः सर्वाः श्रियोऽपि ध्रुवं। ताभ्यः सम्पतिताः किलात्र विषये काच्यस्ततः कान्यसौ कीर्त्या भूनगरी कथन्नु परता संज्ञां भवेत् साम्प्रतं। मनो मम ह्यतं त्वया वरद वेणुगोपात्मना मतिश्च मम मोहिता भवति नायके गायके। इयं च कविता रता त्वयि कलापमौलौ कला परत्र विरतां परं कृतिरियं समाप्ता ततः इति श्रीवरदभवस्तवः समाप्तः।